स्निग्धापङ्गाविलोकनीं भगवतीं मन्दस्मिता श्रीमुखीं वात्सल्यामृतवर्षिणीं सुमधुरां संकीर्तनलापिनीं श्यामङ्गीं मधुसिक्तासक्तिम् अमृतानन्दात्मिकामीश्वरीं ध्यायामोदवलावगुणतरावतीं तेजोमयीं नैष्टिकीं स्निग्धापङ्गाविलोकनीं भगवतीं मन्दस्मिता श्रीमुखीं वात्सल्यामृतवर्षिणीं सुमधुरां संकीर्तनलापिनीं श्यामङ्गीं मधुसिक्तासक्तिम् अमृतानन्दात्मिकामीश्वरीं ध्यायामोदवलावगुणतनावतीं तेजोमयीं नैष्टिकीं स्निग्धापङ्गाविलोकनीं भगवतीं मन्दस्मिता श्रीमुखीं वात्सल्यामृतवर्षिणीं सुमधुरां संकीर्तनलापिनीं श्यामङ्गीं मधुसिक्तासक्तिम् अमृतानन्दात्मिकामीश्वरीं वात्सल्यामृतवर्षिणीं सुमधुरां संकीर्तनलापिनीं श्यामङ्गीं मधुसिक्तासक्तिम् अमृतानन्दात्मिकामीश्वरीं ध्यायामोदवलावगुणतनावतीं तेजोमयीं नैष्टिकीं स्निग्धापङ्गाविलोकनीं भगवतीं मन्दस्मिता श्रीमुखीं वात्सल्यामृतवर्षिणीं सुमधुरां संकीर्तनलापिनीं श्यामङ्गीं मधुसिक्तासक्तिम् अमृतानन्दात्मिकामीश्वरीं अमृतानन्दात्मिकामीश्वरीं अमृतानन्दात्मिका